अत एकहल मध्ये अनादेशादेर लिटि वैष्णवी अत एकहल मध्ये नादेशादेर लिटि अत एकहल मध्ये नादेशादेर लिटि थलि च सेटि थलि च सेटि थलि च सेटि त्र फल भज त्रपश्च त्रिफल भज त्रपश्च त्रिफल भज त्रपश्च राधो हिंसायां राधो हिंसायां राधो हिंसायां वाज्रभ्रमुत्रसाम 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 फणांच सप्तानां फणांच सप्तानां फणांच सप्तानां नशसदवादि गुणानां नशसदवादि गुणानां नशसदद तत्र शस इति भवितव्यं न श सदद इति इति अस्ति किल हाइफन बट हाइफन शुड बी प्लेस्ड आफ्टर सकार न शस दद वादि गुणानां न शस दद वादि गुणानां न शस दद वादि गुणानां अर्वणस्त्र सावनयः अर्वणस्त्र सावनयः अर्वणस्त्र सावनयः मघवा बहुलम् मघवा बहुलम् मघवा बहुलम् भस्य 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 पादपत् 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 वसो संप्रसारणम् वसो संप्रसारणम् वसो संप्रसारणम् वाह ऊठ वाह ऊठ वाह ऊठ श्वयुवमघोनाम् अतद्धिते श्वयुवमघोनाम् अतद्धिते श्वयुवमघोनाम् अतद्धिते अल्लोपो नः अल्लोपो नः अल्लोपो नः शपूर्वहन्धृतराज्ञामणि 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 विभाषा निश्योः विभाषा निश्योः विभाषा निश्योः न संयोगाद्वमन्तात् न संयोगाद्वमन्तात् न संयोगाद्वमन्तात् अचः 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 उदईत् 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 आतो धातोः आतो धातोः आतो धातोः मन्त्रेष्वाङ्ग्यादेरात्मनः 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 तिविंशतेर्डिति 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 तेः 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 नस्तद्धिते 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 अनहष्टकोरेव अनहष्टको अनहष्टको अनहष्टकोरेव अनहष्टकोरेव और गुणः और गुणः और गुणः ढे लोपोकद्रवाः ढे लोपोकद्रवाः ढे लोपोकद्रवाः कद्रवाः कद्रवाः यस्येति च यस्येति च यस्येति च सूर्यतिष्य अगस्
सूर्यतिष्यागस्त्य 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 मत्स्यानां य उपधायाः मत्स्यानां य उपधायाः मत्स्यानां य उपधायाः हलस्तद्धितस्य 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 आपत्यस्य च आपत्यस्य च आपत्यस्य च तद्धिते नाति तद्धिते नाति तद्धिते नाति यच्व्योश्च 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 बिल्वकादिभ्यश्चस्य लुक् बिल्वकादिभ्यश्चस्य लुक् बिल्वकादिभ्यश्चस्य लुक् तुरिष्ठे मे यस्सु तुरिष्ठे मे यस्सु तुरिष्ठे मे यस्सु तेह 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 स्थूल दूर युव ह्रस्व स्थूल दूर युव ह्रस्व स्थूल दूर युव ह्रस्व क्षिप्र क्षुद्राणां क्षिप्र क्षुद्राणां क्षिप्र क्षुद्राणां यणादि परम यणादि परम यणादि परम पूर्वस्य च गुणः पूर्वस्य च गुणः पूर्वस्य च गुणः प्रियस्थिरस्थिरोरु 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 बहुल गुरु वृद्ध त्रिप्र बहुल गुरु वृद्ध त्रिप्र बहुल गुरु वृद्ध त्रिप्र दीर्घ वृंदारकाणां दीर्घ वृंदारकाणां दीर्घ वृंदारकाणां प्रस्थस्फ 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 वर्बर्हि वर वर्बं एकनिमिषं वर्बं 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 हि वर्बं हि ओके तद किम् अस्ति अहमपि कश्चन सन्देहं प्रस्थस्फ वर्बं वर्बं हि प्रस्थस्फ वर्बं हि प्रस्थस्फ वर्बं हि गर्वर्षि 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 त्रब्द्राघि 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 वृन्दाः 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 बहोर्लोपो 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 भूच बहोः भूच बहोः भूच बहोः इष्ठस्य इट् च इष्ठस्य इट् च इष्ठस्य इट् च ज्यादा दीयतः ज्यादा दीयसः ज्यादा दीयसः ररुतो हलादेर्लघोः ररुतो हलादेर्लघोः ररुतो हलादेर्लघोः उत्तमं धन्यवादाः धन्यवादः।